नमो नमः। ईपीजी पाठशालायां भवतः स्वागतम्। अहम् प्रवेश व्यासः, राष्ट्रीय संस्कृत संस्थानस्य जयपुर परिसरे ज्योतिष विभागे सहायकाचार्यः अस्मि। अद्य वयं शकुनशास्त्रस्य विषये पठामः। ज्योतिषशास्त्रस्य त्रिस्कन्धेषु संहितास्कन्धान्तर्गताः विविधविषयाः सन्ति, येषु सम्पूर्णस्य समाजस्य, प्रदेशस्य, क्षेत्रस्य, देशस्य अथवा सम्पूर्णसंसारस्य वा फलविवेचनं क्रियते। ये विषयाः सर्वेषां जनानां सम्बन्धिताः सन्ति, ते सर्वे विषयाः संहिता अन्तर्गताः एव सन्ति। सम्यक् रूपेण येन हितं प्रतिपाद्यते सैव संहिता उच्यते। शकुनशास्त्रमपि संहितास्कन्धान्तर्गत एव भवति। शकुनाधारेण भविष्ये सम्भवितानां शुभाशुभघटनानां ज्ञानं भवति, अतः तद्विषये विस्तरेण वयं पठामः। ग्रहनक्षत्रचारवशात् जनानां शुभाशुभफलव्यञ्जकशास्त्रं ज्योतिषम् उच्यते। शास्त्रमिदं स्कन्धत्रयाधिष्ठितम् अस्ति। ते च स्कन्धाः सिद्धान्त होरा संहिताख्याः प्रसिद्धाः सन्ति। सिद्धान्तस्कन्धः प्रमुखः। अस्मिन्नेव स्कन्धे ग्रहनक्षत्रताराणां गतिसम्बन्धिप्रश्नानाम् उत्तराणि दीयन्ते। यस्मिन् स्कन्धे देवज्ञाः नक्षत्रग्रहचारवशात् व्यष्टिसम्बन्धिनं शुभाशुभफलं कथयन्ति, सः होरास्कन्धः। संहितास्कन्धे तु समष्टिफलं सूचयन्ति सांहितिकाः। संहितशब्दे टा प्रत्यये कृते संहिताशब्दः निष्पन्नो भवति। सम्यक् हितं प्रतिपाद्यं यस्याः सा संहिता इति। सामासिकविग्रहेण च अस्य पदस्य अर्थः सम्पद्यते यत् सम्यक् हितप्रतिपादकः शब्दः। अतः एतादृशाः ग्रन्थाः येषु जनसामान्यहिताय अथवा लोकहितपरकविषयाणां सम्यक्तया प्रतिपादनं प्राप्यते, ते संहिताशब्देन उच्यन्ते। अयं स्कन्धः सर्वतोभावेन समष्टिहितकारीभावनाभिः अर्थात् राष्ट्रहितकारीभावनाभिः परिपूर्णो अस्ति। अत एव सः भागः विद्वद्भिः संहितानाम्ना प्रख्यापितः। ज्योतिषशास्त्रस्य संहिताभागः स्वस्मिन्नेव पूर्णां विलक्षणतां स्थापयति। वस्तुतः ज्योतिषशास्त्रस्य स्कन्धत्रयाधिष्ठितशाखाप्रशाखादिभिः मानवजीवने समष्टिगतं फलं येन शास्त्रेण सम्प्राप्यते तत् संहितेति उच्यते। अर्थात् अस्य शास्त्रस्य समष्टिगतं फलप्रतिपादनम् एव मुख्य उद्देश्यं वर्तते। संहिताशास्त्रे सम्पूर्णचराचराणां जडचेतनानां विषयाणां वर्णनं लभते। अस्मिन् आन्तरिक्षीयघटनानां शुभाशुभफलेन सह अन्येपि महत्त्वपूर्णविषयाः विशेषेण वर्णिताः सन्ति। तेषु विषयेषु अन्यतमम् अस्ति शकुनशास्त्रम्। शकुनशास्त्रेण शुभाशुभफलविचारविषये सत्यमिदमस्ति यत् कस्यापि कार्यस्य आरम्भात् प्रागेव अतिध्यानेन शकुन अपशकुनविचारपरम्परा भारते बहुपूर्वकालादेव आसीत्। अद्यावधिरपि विज्ञैः, जनसामान्यैः, ग्राम्यैः, अनधीतशास्त्रैः अपि शकुनविचारः क्रियते एव। स्वप्नदृष्टपदार्थवत् जाग्रत् अवस्थायां दृश्यमानपदार्थाः लोकव्यवहारे शकुनापशकुननाम्ना व्यवह्रियन्ते। भारतीयसमाजे सर्वेष्वपि धर्मेषु शकुनानि स्वीक्रियन्ते। रामायणकालिकसमाजे तु यात्राविवाहोत्सवजातकादौ नूतनग्रहप्रवेशसमये, यज्ञयागाद्यवसरे, युद्धप्रस्थानसमये, देवदर्शन राजदर्शनादि महत्त्वपूर्णकार्येषु शकुनापशकुनविचारः क्रियते स्म। शरीराङ्गानि, पशुपक्षिणां चेष्टाः, आकाशस्य मलिनता निर्मलता च, पुरुषाणां दक्षिणाङ्गस्फुरणं, स्त्रीणां वामाङ्गस्फुरणं, किमपि शुभं वा अशुभं वा फलं शकुनापशकुनं व्यञ्जयति एव। अत एव अस्य विचारः करणीयः इति विदुषां मतिः। तदर्थमेव उक्तं नोल्लङ्घयेत शकुनम् इति। शकुनशास्त्रस्य परिचयः। कस्यापि वस्तुनः विषयस्य वा अस्वीकृतिः सामान्यवार्ता।
परन्तु कस्यापि वस्तुनः विषयस्य वा रहस्यं ज्ञात्वा तथ्यं च परीक्ष्य तत्स्वीकृतिः विशिष्टा वार्ता। शकुनशास्त्रस्य इदमेव रहस्यं यत् प्रत्येकघटनायाः सूचना प्रागेव लभ्यते। प्रकृतौ जायमानानां घटनानां सूचनाः प्रकृत्या एव दीयन्ते। यथा उदाहरणानि प्रस्तूयन्ते। ग्रामीणजनाः सम्यक् जानन्ति यत् यदा ग्रामे महामारी सम्भविता भवति तदा गौरय्या पक्षी ग्रामात् बहिः परावर्तते। एवमेव वने यदा सिंहः गच्छति तदा तत्परितः बहवः पक्षिणो अपि शब्दान् कुर्वन्तः चलन्ति। अनेन अन्यपशवः सावधानाः भवन्ति यत् सिंहः इत एव आगच्छति। यद्यपि पक्षिणां प्रयत्नः न भवति अन्यान् सूचयितुं, पुनरपि तेषाम् अयं स्वभावः एव, किं ते शब्दैः सूचयन्ति इति एव शकुनमुच्यते। विभागदृष्ट्या शकुनस्य द्वौ भेदौ भवतः। प्रथमस्तु व्यष्टिशकुनं, द्वितीयः भेदः समष्टिशकुनं। व्यष्टिशकुनैः व्यक्तिविशेषस्य शुभाशुभघटनाः व्यञ्जयन्ते, समष्टिशकुनैस्तु समष्टिघटनाः व्यञ्जयन्ते। व्यष्टिशकुनेषु मनुष्याणां दक्षिणवामाङ्गस्फुरणं, हृदयकम्पनम्, अकस्मात् आगतं स्वेदः, करतलेषु कण्डूः, पशुपक्षिणां चेष्टाः शब्दाश्चान्तर भवन्ति। समष्टिघटनासु शकुनेषु च मूर्तीनां रुदनं, विस्फोटः, हसनं चान्तर भवति। एवमेव अन्यान्यपि चिह्नानि भवन्ति। एतेषां शकुनचिह्नानाम् इदमेव रहस्यं यत् एतानि किमपि सूचयन्ति। भद्रबाहुसंहिताकारः भणति यत् परिवेश उल्कापात विद्युत् अभ्र सन्ध्या मेघ वात प्रवर्षण गन्धर्वनगर मेघ गर्भलक्षण उत्पात ग्रहचार ग्रहयुद्ध स्वप्न मुहूर्त नक्षत्र तिथि करण शकुनादि निमित्तैः तद्द्वारा व्यक्ति समाज शासन राज्य राष्ट्र वर्षण अवर्षण सुभिक्ष दुर्भिक्ष सुख दुःख लाभ अलाभ जय पराजय आदीनाम् इष्ट अनिष्टयोः प्रतिपादनं कर्तुं शक्यते। तदेव महान्तः शाकुनविदः वसन्तराजः अपि ब्रूते यदस्ति किञ्चित् जगतीह वस्तु स्मृतं श्रुतं स्पृष्टमथापि दृष्टं स्वप्नान्तराद्यात् प्रतिपादितं तत् फलप्रदत्वाच्छकुनं वदन्ति। वसन्तराजस्तु शकुनानि प्रमाणत्वेन स्वीकरोति। यथा लोके वेदाः प्रमाणं, यथा अष्टादशस्मृतयः प्रमाणं, यथा पुराणानि अष्टादशसङ्ख्यकानि प्रमाणं, तथैव विशुद्धबोधाव्यभिचारीभावात् शकुनागमः शकुनसिद्धान्तोऽपि प्रमाणं। यथोक्तं तेन वेदः प्रमाणं स्मृतः प्रमाणं लोके पुराणानि यथा प्रमाणं विशुद्धबोधाव्यभिचारीभावात् तथा प्रमाणं शकुनोद्गमोऽयम्। अस्मिन् जगति यत्किमपि शुभाशुभं घटति प्रकृतौ पूर्वमेव तस्याः भूमिकायाः निर्माणं भवति। यथा कस्यापि भित्तेः पतनं भविष्यति, परन्तु तस्य पतनं सूक्ष्मरूपेण बहुकालात् पूर्वमेव आरम्भः भवति। वयं तु तद् ज्ञातुं समर्थानः भवामः, परन्तु जन्तवः तस्य ज्ञानं कर्तुं समर्थाः भवन्ति। अत एव श्वानबिडालादिप्राणिनः पूर्वमेव रोदनम् आरम्भं कुर्वन्ति अथवा ततः पलायनं कुर्वन्ति। ते बहुकालात् पूर्वमेव तस्याः भित्तेः अथवा गृहस्य पतनं जानन्ति। प्रकृतौ यत्किमपि घटितं भवति तस्य पूर्वनिमित्तानि लोके ब्रह्माण्डे च दृश्यन्ते। प्राचीनाचार्याः एतद् ज्ञातवन्तः। अतः कारणादेव भविष्ये सम्भवितघटनानां ज्ञानार्थे प्राकृतिकब्रह्माण्डीयपरिवर्तनानाम् अध्ययनम् आवश्यकं भवति इति तैः विहितम्। अत एव आचार्यवराहमिहिरेण बृहत्संहिताग्रन्थे लिखितं यत् प्रतिक्षणं दैवज्ञेन वातावरणस्य ब्रह्माण्डस्य च सततपरिवर्तनानाम् अध्ययनं करणीयं। तेन भविष्ये सम्भावितानां घटनानां ज्ञानं कर्तुं शक्यते। अतः चतुर्दिक्षु अहोरात्रकाले सततरूपेण देवज्ञस्य अवधानं स्यात्। अतः चत्वारः नक्षत्रदर्शकानां देवज्ञानां नियुक्तिः कार्या, येन प्रकृतो ब्रह्माण्डे च प्रतिक्षणपरिवर्तनानां ज्ञानं भवितुं शक्यते। यथोक्तं तानि शुभाशुभनिमित्तानि सामान्यानि च जगतः प्रतिपुरुषं पार्थिवे च प्रतिक्षणम् अनन्यकर्माभियुक्तेन दैवज्ञेन चिन्तयितव्यानि न चैकाकिना शक्यन्ते अहर्निशम् अवधारयितुं निमित्तानि
तस्मात् सुभृतेनैव दैवज्ञेन अन्येऽपि तद्विदश्चत्वारः कर्तव्याः तत्र एकेनेन्द्रिय आग्नेय च दिग् अवलोकयितव्या याम्या नैरृति चान्येनैव वारुणी वायव्या चोत्तरा चेशानी चेति यस्मात् उल्कापातादीनि शीघ्रम् अपगच्छन्ति इति तस्याश्चाकारवर्णस्नेहप्रमाणादिग्रहवृक्षोपघातादिभिः फलानि भवन्ति. अस्मिन् पद्ये तेनोक्तं यत् एकेन देवज्ञेन पूर्व आग्नेयदिशा च सततरूपेण अवलोकनीया, अन्येन दक्षिणा नैरृतिदिशा च सततरूपेण अवलोकनीया, तथैव अन्येन पश्चिमा वायव्या च दिशा अवलोकनीया, तथा च चतुर्थेन देवज्ञेन उत्तरा ईशानीदिशा च अवलोकनीया सततरूपेण. एवं प्रकारेण अनेकवर्षाणाम् अन्वेषणोपरान्तं ज्योतिषशास्त्रस्य संहिताग्रन्थानां शकुनशास्त्रस्य च निर्माणम् अभवत्. तैः बहुकालात् पूर्वं बहुवर्षकालपर्यन्तं प्रकृतौ घटितानां विचित्रघटनां प्राणीनां विचित्रव्यवहाराणां सम्यक् रूपेण विवेचनं कृतं, तेषां सङ्कलनं कृत्वा शकुनशास्त्रस्य निर्माणं कृतं. तैः देवज्ञैः रात्रौ अन्तरिक्षे उल्कापाताः, ग्रहयुद्धं, दिग्दाहादि दृष्टानि, दिवाकाले सन्ध्याकाले च वृक्षाणां, जन्तूनां, मेघानां वैचित्र्यं दृष्टम्. एतेषां वैचित्र्याणां फलानि अपि कालान्तरेण दृष्ट्वा तैः संहिताग्रन्थेषु तेषां वर्णनं कृतम्. अत एव शकुनशास्त्रं संहिताशास्त्रस्यैव एकभागरूपेण ज्ञायते. संहिताग्रन्थेषु उक्तं यत् सन्ध्याकाले विविधनिमित्तानि दर्शनीयानि भवन्ति, तेषां सम्यक् अध्ययनेन शुभाशुभफलानि ज्ञातव्यानि भवन्ति, यथा पशवः, पक्षिणः, वायुः, अर्कचन्द्रमसोः परिवेशाः, परिधिः, प्रतिसूर्यः, भास्करस्य उदयास्तसमये तीर्यक्स्थिता मेघरेखा, इन्द्रधनुः, गन्धर्वनगरं, सूर्यरश्मयः, रजः, अभ्रवृक्षः, दण्डः, रविकिरण, जल, मरुतां सङ्घात् इत्यादयः. इदानीं शकुनशास्त्रस्य भेदानां विषये पठामः. विषयप्रतिपादनदृष्ट्या शकुनशास्त्रं भागद्वये विभक्तमस्ति. प्रथमस्तु ग्रहनक्षत्रराशिदिवसेषु वा फलितज्योतिषान्वितं शकुनशास्त्रं, तथा दृश्यपदार्थैः परिणामव्यञ्जकं शकुनशास्त्रं. यद्यपि उभयोर्मध्ये भेदः कर्तुं न शक्यते, यतोहि दृश्यशकुनेष्वपि कालसमयनक्षत्रादीनां विचारः बहुधा भवति, तथा फलितशकुनेष्वपि बाह्यचिह्नानि अपेक्षन्ते एव. तथापि सूक्ष्मदृष्ट्या फलितशकुनयोर्मध्ये भेदः कर्तुं शक्यते. अत्र शकुनमधिकृत्य एव विवेचनं विधीयते. शकुनानां बहवः प्रकाराः, बहवश्च तत्र निमित्तभूतपदार्थाः भवन्ति. शकुनानां भेदेषु वामशकुनानि, दक्षिणशकुनानि, पुरुषशकुनानि, स्त्रीशकुनानि, नपुंसकशकुनानि, ग्रामशकुनानि, वनशकुनानि, यात्राशकुनानि तथा अन्यानि शकुनानि शकुनग्रन्थेषु वर्णितानि सन्ति. तदेव आचार्यवराहमिहिरः शकुनभेदान् प्रकटयन् वदति, ग्रामाख्याम्बुभव्योमद्यूनिशोभयचारिणः ऋतयातेक्षितोऽवतेषु ग्राह्याः पुंस्त्रीनपुंसकाः. तथा च शकुनानां निमित्तभूतपदार्थेषु पशुपक्षिणां शब्दाः, तेषां चेष्टाः, स्वप्नाः, आत्माङ्गानां स्फुरणं, कम्पनं, शरीरस्य विभिन्नस्थानेषु कण्डूः, आकाशात् विभिन्नप्रकारका वृष्टिः, ग्रहाकृतिषु परिवर्तनं, मूर्तिपाषाणपरिवर्तनं, जले परिवर्तनं, यात्रायां पदार्थप्राप्तिः, छिक्काः, गृहगोदिकायाः पातः, तथा इतोपि बहवः पदार्थाः शकुनसूचकहेतवः भवन्ति. इदानीं पूर्वोक्तशकुनभेदानां संक्षेपेण परिचयः. वामशकुनानि. शकुनशास्त्रे शकुनानां फलं दिशानुसारमपि भवन्ति, तथा येन शकुनमनुभूतमनुभूयते वा तस्य कस्मिन् पृष्ठे शकुनं घटितम् इत्यस्य ज्ञानेनैव शुभाशुभफलानि शुभाशुभफलानाम् अपि निर्धारणं भवति. यथा स्त्रीणां वामाङ्गानां स्फुरणं शुभसूचकं, तथा च पुरुषाणां वामाङ्गानां स्फुरणम् अशुभं सूचयति. तथैव यात्रासमये वामभागतः कश्चित् पशुः, पक्षी वा गच्छति, तस्य वामशकुनभेदत्वेन गृह्यते. दक्षिणशकुनानि. मनुष्याणां दक्षिणपृष्ठगमनादपि अनेकानि फलानि ग्रन्थकाराः निर्दिशन्ति. यथा यात्रासमये मार्जारकुटादीनां दक्षिणपृष्ठस्थितिः शुभा न मन्यते, तथैव अन्येषां जन्तूनां दक्षिणदिशि गमनं किं फलदायकं भवति इत्यपि दक्षिणशकुने एव विचार्यते.
तथैव दक्षिण अंगानां स्फुरणं किं फलं करिष्यति इत्यपि दक्षिण शकुने एव गृह्यते। ग्राम शकुनानि समष्टि शकुन विचारणे येषां निमित्तानां चर्चा क्रियते तानि निमित्तानि कदाचित् आकाशे कदाचित् ग्रामे एव दृश्यन्ते। येषां दर्शनं ग्रामे भवति तेषां संज्ञा ग्रामशकुनानि भवति। यथा कदाचित् कुक्कुराः सामूहिकरुदनं कुर्वन्ति तदा ग्रामसङ्कटं सूचयन्ति। अपि च काकाः चक्राणि विनिर्माय ग्रामनाशस्य शब्दान् कुर्वन्ति। एतादृक्शकुनानि ग्रामशकुनानि कथ्यन्ते। वनशकुनानि यथा ग्रामस्य शुभाशुभसूचकशकुनानि भवन्ति तद्वदेव वने जातशकुनानि वनशकुनानि भवन्ति। आचार्यवराहमिहिरः वदति यत् ग्रामारण्यप्रचाराध्यं लोकादेवोपलक्षयेत् सञ्चिक्षिप्सूरहं वच्मि यात्रामात्रप्रयोजनं। तत्र पशुपक्षिणां शकुनत्वेन विशेषफलं विहितमस्ति। यतोहि जन्तवः प्रकृत्याः सामीप्ये निवसन्ति, प्राकृतिकपरिवर्तनानां ज्ञानं तेभ्यः प्रथमतो भवति, अतः तेषां घटनायाः प्रागेव प्रतिक्रिया भवति। पशुपक्षिणाम् अस्याः क्षमतायाः सूक्ष्मरूपेण अध्ययनं प्राचीनाचार्यैः कृतम्। इदानीमपि ग्रामेषु वृद्धजनाः पक्षीणां पशूनां च व्यवहारं दृष्ट्वा वर्षायाः पूर्वानुमानं कुर्वन्ति, परन्तु ज्ञानमेतत् आङ्ग्लशिक्षायाः प्रभावात् विलुप्ततां गच्छन्नस्ति। परन्तु अन्येषु देशेष्वपि पशुपक्षिणां विचित्रव्यवहारवशात् भविष्ये सम्भावितानां घटनानां विषये विचारः क्रियते। तस्य एकम् उदाहरणमत्र प्रस्तूयते। 75-उत्तर-21शततमे वर्षे चीनदेशे केवलानां सरीसृपाणां विविधजन्तूनां च व्यवहारं दृष्ट्वा केचन दिनानां पूर्वमेव आपदायाः भविष्यवाणी कृता। चीनदेशस्य हेचिङ्ग् प्रदेशस्य जनाः सर्वकारेण अन्यत्र प्रस्थापिताः। दिनद्वयोपरान्तं तस्मिन् नगरे 7.3 मैग्निट्यूट् शक्तेः भूकम्पः घटितः, तेन सहस्राधिकजनानां प्राणाः रक्षिताः। तदनन्तरं वैज्ञानिकैः प्राणिनां विचित्रव्यवहारः आपदां पूर्वानुमानस्य मानकविधिरूपेण स्वीकृतः। अतः पशुपक्षिभिः निर्दिष्टशकुनैः जनानां रक्षणमपि भवितुं शक्यते इति आधुनिकाः वैज्ञानिकाः अपि आमनन्ति। अनन्तरम् अस्मिन् विषये बहुशोधकार्याणि प्रचलितानि। सम्पूर्णविश्वे युनैटेड् स्टेट्स् जियोलाजिकल् सर्वे USGS नाम्ना एका सर्वमान्या संस्था अस्ति। सा आपदां विषये सर्वाधिकं शोधकार्यं करोति। तेनापि जन्तूनां विचित्रव्यवहारः आपदां पूर्वानुमानस्य एकमानकविधिरूपेण स्वीकृतः। अनेकेषु देशेषु विज्ञानस्य एका शाखारूपेण स्वीकृत्य जन्तूनां विचित्रव्यवहारस्योपरि विश्वविद्यालयेषु शोधकार्याणि प्रचलन्ति, बहु धनव्ययमपि क्रियते। तादृशः प्रयासः अस्माकम् आचार्यैः प्राचीनकाले एव कृतः आसीत्। आदिकाव्ये रामायणादारभ्य महाभारते पुराणेषु विशेषतया ज्योतिषशास्त्रस्य संहिताग्रन्थेषु प्राचुर्येण जन्तूनां पशुपक्षिणां विचित्रव्यवहारवशात् फलानि वर्णितानि सन्ति। इदानीं वैज्ञानिकाः शोधकार्ये रताः सन्ति यत् के प्राणिनः सन्ति येषाम् अध्ययनेन आपदां पूर्वानुमानं कर्तुं शक्यते। अस्य उत्तरम् आचार्यवराहमिहिरेण 5वीं शताब्द्यां बृहत्संहितायां विहितम्। आचार्यवराहमिहिरेण केषां केषां जन्तूनां सततरूपेण अध्ययनं करणीयम् इति निर्दिष्टम्। तेषां पशुपक्षिणां रात्रिचर दिनचर उभयचररूपेण विभागाः कृताः। आचार्यवराहमिहिरेण प्रदत्तानि नामानि आधुनिकशोधकर्तॄणां कृतेऽपि बहु लाभाय भविष्यन्ति। तेन बृहत्संहिताग्रन्थस्य विरुताध्याये तेषां पशुपक्षिणां नामानि एवं निर्दिष्टानि: श्यामा, वाजिकः, शशग्नः, वज्जुलः, मयूरः, श्रीकर्णः, चक्रवाकः, चाषः, अण्डीरकः, खञ्जरीटकः, शुक, काकः। त्रयः प्रकारकाः कपोताः: अपाण्डु, चित्रकपोत, कुङ्कुमध्रूमश्चेति। त्रयः कपोताः: भारद्वाज, कुलालकुक्कुटः, गर्ताकुक्कुटः, गर्दवः, हारितगृद्धौ, वानरः, फेण्टः, कृकवाकुः, करायिकः, चटकाः। एते सर्वे दिवसचराः प्रोक्ताः तेन, अर्थात् दिवाकाले एतेषां शकुनानि द्रष्टव्यानि। लोमाशिका, उलूकचेटी, छिप्पिका, वल्गुल्यूलुकौ, शशकश्च,
एते रात्रौ चरन्ति, अर्थात् एतेषां विषये रात्रिकाले सततरूपेण चिन्तनं करणीयं। यदि सर्वे स्वकालोत्क्रमचारिणः स्युः, अर्थात् यदि रात्रिचराः दिवा चरन्ति, दिवाचरश्च रात्रौ चरन्ति, तदा देशस्य नाशः नृपस्य नाशो वा भवति। तथा च अन्येऽपि जन्तवः निर्दिष्टाः, अश्वः, सर्पः, ऊष्रः, चित्रकः, सिंहः, ऋक्षः, मृगः, गोधा, नकुलः, हरिणः, श्वानः, अजः, गौः, व्याघ्रः, हंसः, मृगः, शृगालः, कोकिलः, मार्जारः, सारसः, वराहः, एते द्युनिशमपि चरन्ति। परन्तु एतेषां समेषां पशुपक्षिणां जन्तूनां सततरूपेण विचित्रपरिवर्तनानाम् अध्ययनं करणीयमिति आचार्यवराहमिहिरेण निर्दिष्टम्। इत्येवं प्रकारेण ग्रामवनशकुनानि निर्दिष्टानि। यात्राशकुनानि, शकुनभेदेषु यात्राशकुनानामपि महत्त्वपूर्णं स्थानं विद्यते। जनाः शकुनान्तराणि विचारयन्ति न वा, परन्तु यात्रारम्भसमये यात्रायां वा मार्जार, कुक्कुर, काकादीनाम् आगमनशकुनानि अवश्यमेव चिन्तयन्ति। आचार्यवराहमिहिरः वदति यत् गच्छस्तिष्ठतो वापि दिशि यस्यां व्यवस्थितः विरोति शकुनोवाच्यस्तद्दिग्जेन समागमः। अतः यात्रारम्भसमयेऽपि फलचिन्तनकारणादेव शकुनग्रन्थेषु यात्राप्रकरणानि पृथक्तया निक्षिप्यन्ते। इदानीं स्वप्नशकुनानि, तेषां वैज्ञानिकता च प्रकटीयते। यदा वयं स्वप्नं पश्यामश्चेत् तस्य किमपि शुभं वा अशुभं वा फलं भवेत् इति चिन्तयामः। इदमेव स्वप्नशकुनम् उच्यते। अत्र इदं रहस्यं यत् प्रकृतौ जायमानानां घटनानां सूचना प्रकृत्या प्रागेव दीयते, तद्वदेव व्यष्टिघटनानां सूचनाः प्रागेव अस्माकं शरीराङ्गैः दीयन्ते। अतः शकुनं विज्ञानं स्यात्। परन्तु वैज्ञानिकैः शकुनशास्त्रस्य वैज्ञानिकता न स्वीक्रियते, यतोहि प्रत्येकस्वप्नः न हि शकुनं, तथा शरीराङ्गानां स्फुरणमपि न हि शुभाशुभं विनक्ति। अङ्गानां स्फुरणं तु अन्यकारणाद् अपि भवितुं शक्यते, अन्यकारणादेव स्वप्नसृष्टिरपि भवति। अत एव स्वप्नशकुनं नास्ति इति विज्ञानस्य मतमस्ति। इदानीं कीदृशः स्वप्नः शकुनत्वेन ग्राह्यः इति विषये संहिताकाराणां मतं वयं पठामः। स्वप्नानां शकुनविषये भद्रबाहुकारः सम्यक् विवृणोति। तन्मतानुसारं प्रकारदृष्ट्या स्वप्नाः अष्टविधाः भवन्ति। तत्र पापरहितपुरुषेण मन्त्रसाधनाद्वारा यः स्वप्नः दृश्यते सः मन्त्रज्ञस्वप्न उच्यते। वातादिदोषैः समुत्पन्नः स्वप्नोऽपि दोषजः स्वप्नः कथ्यते। तृतीयप्रकारकः स्वप्नः दृष्टः उच्यते। चतुर्थः श्रुतः स्वप्नः उच्यते। पञ्चमः अनुभूतस्वप्नः उच्यते। षष्ठः चिन्तनोत्पन्नः स्वप्नः उच्यते। सप्तमः स्वभावजः स्वप्नः उच्यते। तथा च पुण्यपापानां ज्ञापकः देवस्वप्नो अष्टमः स्वप्नः उच्यते। अष्टमस्य स्वप्नस्य दैवस्वप्न इति संज्ञा भवति। यथोक्तमपि मन्त्रपापदूरस्थो वातातिदोषजस्तथा दृष्टः श्रुतोऽनुभूतश्च चिन्तोत्पन्नः स्वभावजः पुण्यं पापं भवेद्दैवं मन्त्रज्ञो वरदो मतः तस्मात्तौ सत्यभूतौ च शेषाः षट् निष्फला स्मृताः। वैज्ञानिकैः स्वप्नः स्वीक्रियते, परन्तु स्वप्नानां शकुनत्वं नाङ्गीकुर्वन्ति ते, यतोहि प्रत्येकस्वप्नः सत्यं न भवति। अत एव प्रत्येकस्वप्नः शकुनत्वेनापि न स्वीक्रियते। तर्हि कीदृशः स्वप्नः शकुनं स्यात् इति प्रश्नस्य उत्तरदानार्थमेव स्वप्नानां विभागाः कृताः। प्रागुक्तस्वप्नेषु मन्त्रज्ञः तथा देवस्वप्नः सत्यताम् उपैति, तस्मादेव द्वयोरेव शकुनत्वं सिद्धमस्ति। शेषषट् स्वप्नाः निष्फलाः एव भवन्ति, यतोहि युक्ताहारविहारं विना, युक्तस्वप्नावबोधं विनापि स्वप्नः द्रष्टुं शक्यते। समयेन मलमूत्रत्यागाभावेऽपि तत्सम्बन्धिस्वप्नानां दर्शनं भवत्येव। अतः मन्त्रज्ञदेवस्वप्नं च शकुनत्वेन गृह्यन्ते। भद्रबाहुसंहितायां सप्तविधशकुनप्रकाराः वर्तन्ते। तत्र अशुभस्वप्नस्य शान्त्यर्थं सत्यं वदेत् इति वदति आचार्यः। ब्रूयाद्वै सद्वचः किञ्चित् नासत्यं वृद्धये हितं। दुर्गासप्तसत्यां त्रिविधोत्पातानां शमनाय दुर्गापाठविधिः प्रोक्तः। उपसर्गानशेषांस्तु महामारी समुद्भवान् तथा त्रिविधमुत्पातं माहात्म्यं शमयेन्मम। शकुनस्य प्रयोजनं कथयिता वसन्तराजेनोक्तं
यत् शकुनं ज्ञात्वा कार्ये कष्टं वारयितुं शक्यते तथा कार्यसिद्धिं कर्तुं शक्यते। यथोक्तं सापायमेतं निरपायमेतत् प्रयोजनं भावि ममेति बुद्ध्या अशंशयं शाकनुशास्त्रविज्ञो जहाति चोपक्रमते मनुष्यः। अशुभ स्वप्नदर्शनानन्तरं ओंकारं जपेत् इति पाठः प्राप्यते बृहत् भद्रबाहु संहितायाम्। इदानीं शकुनशास्त्रस्य इतिहासविषये किञ्चित् जानीमः। सर्वज्ञानमयो हि सः इति मनुवचनात् वेदशब्दः ज्ञानसूचकः विद्यते। भारतीयसंस्कृतवाङ्मयस्य तथा शास्त्राणां प्रमाणं वेदाः एव। कृष्णद्वैपायनमुनिना व्यासेन प्रयोगदृष्ट्या वेदानां विभागः कृतः। तत्र प्रथमः ब्राह्मणं, द्वितीयम् आरण्यकं, तृतीयश्च उपनिषत्। एतदनन्तरमेव महर्षयः वेदाङ्गानि पृथक्चक्रुः। इतोपि सारल्यं कर्तुं पुराणानि कृतानि, सूत्रग्रन्थाः, स्मृतिग्रन्थाश्च विलिखिताः। ज्योतिषशास्त्रस्य ज्ञानं सर्वेष्वपि वेदवेदाङ्गपुराणेषु यत्र तत्र उपलभ्यन्ते एव। एवं शकुनशास्त्रं सूत्रत्वेन सूत्रग्रन्थेषु सूचितं दृश्यते। आश्वलायनगृह्यसूत्रे ग्रामकपोतानाम् अरण्ये तथा च अरण्यकपोतानां गृहे नीडनिर्माणम् अशुभं सूचितम्। इयमेव शकुनप्रक्रिया संहिताग्रन्थानां प्राणाः। पारस्करगृह्यसूत्रे ताराणाम् आकृतिः दृष्ट्वा तथा आकाशस्य वर्णानुसारमपि समष्टिशुभाशुभशकुनानि कथितानि सन्ति। साङ्ख्यायनगृह्यसूत्रे सूत्राणां मध्ये मधुमक्षिकाभिः गृहे नीडनिर्माणं तथा काकपक्षिणां रात्रौ शब्दकरणम् अशुभं सूचितम्। पाणिनेः अष्टाध्यायीग्रन्थेऽपि वाताय कपिलाविद्युत् इति सूत्रे विद्युत्निमित्ते कपिलाविद्युत् वायुसूचकं भवति इति उक्तम्। एवं सूत्रग्रन्थेषु शकुनसूचकसूत्राण्येव शकुनशास्त्रस्य मूलमिति प्रतिभाति। संस्कृतवाङ्मये, संस्कृतसाहित्ये, वाल्मीकिरामायणे, महाभारते, संस्कृतनाटकेषु, संस्कृतकाव्येषु च सर्वत्रापि शकुनसूचकसंवादाः, वाक्यानि, प्रसङ्गाः लभ्यन्ते। तथा संहिताग्रन्थेष्वपि शकुनाध्यायरूपेण पृथक्रूपेण अध्यायः एव निरूपितः वर्तते। आधुनिकसमयेऽपि शकुनसत्ता स्वीक्रियते एव। तथा सम्प्रति लोकोक्तिभिः शकुनचर्चा बहुधा श्रूयते ग्रामेषु। घागभड्डरी प्रभृतयः लोकज्योतिर्विदः शकुनपरम्पराम् अग्रे सारयन्ति एव। शकुनशास्त्रे बहवः ग्रन्थाः रचिताः सन्ति, इदानीमपि लिख्यन्ते च। ग्रामेषु जनाः विविधशकुनानि जानन्ति। शकुनशास्त्रस्य ग्रन्थेषु सर्वाधिकमहत्वपूर्णः ग्रन्थः वर्तते वसन्तराजस्य वसन्तराजशाकुनं, तथा च वराहमिहिरस्य बृहत्संहितायां, बल्लालसेनस्य अद्भुतसागरे, भद्रबाहुरचितस्य भद्रबाहुसंहितायां, वसिष्ठस्य वसिष्ठसंहितायां, नारदस्य नारदसंहितायां, नारदस्य मयूरचित्रकग्रन्थे च शकुनानां विषये विस्तरेण वर्णनं प्राप्यते। एवं प्रकारेण शकुनशास्त्रस्य कालान्तरेण बहुप्रचारः जातः। यतोहि शकुनशास्त्रात् फलकरणार्थं न तु जन्मकुण्डल्याः आवश्यकता भवति, न च प्रश्नकुण्डल्याः निर्माणस्य आवश्यकता भवति। अतः केवलमात्रं परितः दृष्टानां शकुनानाम् अध्ययनादेव ज्ञानस्य फलस्य निर्धारणं कर्तुं शक्यते, अथवा कस्यापि देशस्य प्रदेशस्य वा फलस्य निर्धारणं कर्तुं शक्यते। अत एव शकुनशास्त्रस्य अत्यन्तं वैशिष्ट्यं प्रदर्शितम्। अतः कालान्तरेण शकुनं पृथक् शास्त्रत्वेनैव गृहीतम्। केचन आचार्याः वदन्ति यत् शकुनशास्त्रं होरास्कन्धान्तर्गतम् एव गण्यते, यतोहि शकुनम् एकस्य व्यक्तिविशेषस्यापि फलकथनं करोति। अतः शकुनशास्त्रं संहितास्कन्धे अपि अन्तर्भूतः, तथा च कालान्तरेण होराशास्त्रे अपि केचिदाचार्यैः परिगणितः। अस्मिन् पाठे अस्माभिः शकुनशास्त्रस्य विस्तृतपरिचयः प्राप्तः, शकुनस्य भेदाः, भेदानां च विस्तृत अध्ययनं, तेषां विविध उदाहरणानां माध्यमेन शकुनस्य विशेषता च ज्ञाता, अन्ते शकुनानां प्रमुखग्रन्थानां नामानि च पठितानि। अनेन भवतः शकुनशास्त्रविषयकज्ञानं परिवर्धितं स्यादिति मे आशा। धन्यवादः।